नमो नमः महोदयः। मम नाम अर्पिता श्वेतपद्मा। अहं श्री सदाशिव परिसरस्य छात्रा। इदानीं संस्कृत ओलम्पियाड् प्रथमतया आयोजिता। अस्य माध्यमेन संस्कृत शिक्षणं सरले भवति। संस्कृत शिक्षितुं छात्राः आकर्षिताः भवन्ति। क्रीडा माध्यमेन संस्कृतं शिक्षितुं पठितुं च अस्माकं महान् अवसरः प्रदीयते संस्कृत ओलम्पियाड्। अत्र क्रीडा माध्यमेन संस्कृत वक्तुं तथा वैकरणिक गायनं सुदृढीकर्तुम् एकं महान् अवसरः सम्प्राप्यते। अस्य माध्यमेन संस्कृत अध्ययनं रुचिकरं भवति। संस्कृतेन वार्तालापं कर्तुम् अस्माकम् आत्मविश्वासस्य निर्माणं करोति संस्कृत ओलम्पियाड्। संस्कृत ओलम्पियाड् माध्यमेन संस्कृत वाङ्मय ज्ञानस्य अपि वृद्धिः भवति। क्रीडा माध्यमेन साधारण ज्ञान तार्किक क्षमतायाः च विकासः भवति। मम मते संस्कृत ओलम्पियाड् माध्यमेन छात्रस्य सर्वांगीण विकासः जायते। धन्यवादः। मेरा नाम आशुतोष द्विवेदी है। मैं केंद्रीय संस्कृत विश्वविद्यालय भोपाल परिसर में शिक्षा शास्त्री द्वितीय वर्ष में अध्ययनरत हूँ। जैसा कि कुछ ही समय पहले संस्कृत ओलम्पियाड का एक भव्य और दिव्य आयोजन हुआ। इस संस्कृत ओलम्पियाड के माध्यम से प्रत्येक स्तर पर बच्चों ने, सभी छात्रों ने बड़े ही उत्साहपूर्वक सहभागिता की और अंतर्जाल के माध्यम से किस प्रकार डिजिटल माध्यम से वो संस्कृत ज्ञान को संवर्धित कर सके, कैसे वो संस्कृत ओलम्पियाड में तरह तरह के उसमें हमें ज्ञान प्राप्त हुआ हम सभी को। इसके पूर्व में कई परीक्षाएं हुई, लेकिन हमको डिजिटल माध्यम में परीक्षा देने में हमेशा व्यवधान होते रहे हैं, एक डर लगता था। लेकिन संस्कृत ओलम्पियाड के माध्यम से एक व्यापक स्तर पर प्रत्येक विश्वविद्यालय में हर जगह सभी ने प्रतिभाग किया और संस्कृत ओलम्पियाड प्रथम बार जिस प्रकार हुआ उस प्रकार से अपने सफलतम स्थान को प्राप्त किया। अतः संस्कृत ओलम्पियाड के माध्यम से हम यह कह सकते हैं कि संस्कृत क्षेत्र में एक विशेष, एक नूतन प्रकल्प है और यह प्रकल्प प्रत्येक वर्ष इसी बात होता रहे। ऐसी हम गुरुजनों से प्रार्थना करते हैं। धन्यवाद। सादरं नमो नमः। मम नाम शीतलिति वर्तते। अहं विश्ववारा कन्या गुरुकुल उटी रोहतक इत्यस्मिन् गुरुकुले सम्प्रति अध्ययनरता अस्मि। अस्माकं गुरुकुलस्य अनेकाः भगिन्यः संस्कृत ओलम्पियाड् इति प्रतियोगितायां भागं गृहीतवत्यः आसन्। एषा प्रतियोगिता अस्माभिः अन्तर्जालमाध्यमेन प्रदत्ता। वयम् ऑनलाइन माध्यमेन प्रतियोगितायाः पाठ्यसामग्रीं प्राप्तवत्यः। एषा सामग्री नूनमेव संस्कृतस्य अध्येतॄणां कृते अतीव उपयोगिनी अस्ति। अस्माकं संस्कृतज्ञाने तत्सम्भाषणे च अतिलाभः सञ्जातः। अतएव वयं सर्वापि भगिन्यः केन्द्रीय संस्कृत विश्वविद्यालयं प्रति स्वकीयां हार्दिकीं कृतज्ञतां निवेदयामः, यत्तहि एषा प्रतियोगिता समायोजिता, अन्यच्च अस्याः पाठ्यसामग्री अस्मत्कृते सम्प्राप्ता। धन्यवादः। नमो नमः। अंजलि नाम ध्येयः शास्त्रीकक्षायाः छात्रा अस्मि। अहं श्रीमद्दयानन्द कन्या गुरुकुल चोटीपुरायाम् अध्ययनरता अस्मि। मया अपि ओलम्पियाड् परीक्षायां प्रतिभागः कृतः। तत्र न केवलं संस्कृतस्य अपि तु अन्येषामपि विषयाणां यथा तर्कशक्तिपरीक्षणम् आदीनाम् अपि अभ्यासः जातः, येन अस्माकं योग्यतायाः परीक्षणं जातम्। केन्द्रीयसंस्कृतविश्वविद्यालयस्य अयं प्रयासः अतीव प्रशंसनीयः अस्ति। अनेन प्रयासेन अस्माकं संस्कृतेः संस्कृतस्य च प्रसारं भवति। अतः भविष्यत्काले अपि एवमेव रुचिकराणां परीक्षाणाम् आयोजनं भवेत् इति मम अभिलाषा अस्ति। धन्यवादः। सर्वेभ्यः मम नाम अनुकृतिः अस्ति। मम विद्यालयस्य नाम श्रीमद्दयानन्द कन्या गुरुकुल महाविद्यालय चोटीपुरा इति अस्ति। अहं BA पञ्चम सत्रार्धस्य छात्रा अस्मि। केन्द्रीय संस्कृत विश्वविद्यालयेन आयोजितायां प्रतिस्पर्धायां मया प्रतिभागः कृतः, येन प्रभूतं ज्ञानवर्धनम् अभूत्। तथा च अस्यां प्रतियोगितायां विविधप्रकारकाणां प्रश्नानां विषयाणाम् अपि ज्ञानम् अभूत्, यद् भावी प्रतियोगितानां कृते बहु लाभप्रदमस्ति। तथा च आशासे यद् भविष्यत्कालेपि एतादृशीनां प्रतियोगितानाम् आयोजनं भविष्यति, येन सर्वे विद्यार्थिनः संस्कृतस्य पठनाय, संरक्षणाय, संवर्धनाय च उद्यताः भविष्यन्ति। उक्तिश्च चरितार्थः भविष्यति। सा प्रथमा संस्कृतिर्विश्ववारा। धन्यवादः। नमो नमः। अहं नमिता नामधेया छात्रा अस्मि। अहं श्रीमद्दयानन्द कन्या गुरुकुल महाविद्यालय चोटीपुरायाः BA तृतीय सत्रार्धस्य छात्रा अस्मि।
ओलम्पियाड् परीक्षायां ये विषयाः निर्धारिताः आसन् ते अस्माभिः सम्यक् रूपेण अधीताः। परीक्षायां निर्धारिताः समेऽपि विषयाः संस्कृतभाषायाः मूलज्ञाने संस्कृतवदनस्य च अभ्यासे सहायकाः आसन्। एतादृशी परीक्षा भविष्येपि भवेदेव इति मम आशा अस्ति। धन्यवादः। नमो नमः। कोमलनामाभिधेयाहं श्रीमद्दयानन्दकन्यागुरुकुलमहाविद्यालये नवम्यां कक्षायाम् अध्ययनरता अस्मि। अहम् अतीव प्रसन्ना अस्मि यत् अस्माकं कृते एवं विधाः प्रतियोगिताः आयोज्यन्ते याभिः अस्माकं ज्ञानवर्धनमपि भवति तथा च अन्तर्मनसि उत्साहोऽपि जायते। इमां प्रतियोगितां दत्त्वा मया ज्ञातं यत् केन प्रकारेण प्रश्नाः भवन्ति तथा च प्रतियोगितायाः विधायाः अपि सम्यक् ज्ञानमभूत्। अहम् एवम् अन्तर्जालमाध्यमेन प्रतियोगितां दत्त्वा अतीव प्रसन्ना अस्मि। अतः अहं केन्द्रीयसंस्कृतविश्वविद्यालयम् अनुगृहीतास्मि। अहम् अग्रेपि एवं विधाः प्रतियोगिताः दातुं सदैव अग्रे भविष्यामि। धन्यवादः। नमो नमः। अदितिनामधेया अहं शास्त्रीयसत्रार्थे अध्ययनरता अस्मि। अहं स्नातकीयस्तरे ओलम्पियाड् इति परीक्षां दत्त्वा अत्यधिकम् आनन्दम् अनुभवामि। न केवलं सामान्यज्ञानम् अपि तु सुभाषितैः कारकाणां परिचयः प्रत्ययानां च परिचयः अपि अत्यधिकः रुचिकरः आसीत्। परीक्षायाः माध्यमेन संस्कृतेव योग्यता न अपि तु अस्माकं तार्किकयोग्यता अपि वर्धित। संस्कृतेः प्रसाराय अयं कार्यक्रमः छात्राणां कृते अग्रे सफलीभवेत् एतत् सर्वम् अहं प्रार्थयामि। धन्यवादं च प्रेषयामि। नमो नमः। ममाभिधानं प्रज्ञा अस्ति। अहं श्रीमद्दयानन्दकन्यागुरुकुल चोटिपुरायाः छात्रा अस्मि। अहं शास्त्री द्वितीयवर्षे अध्ययनरता अस्मि। अस्माकं गुरुकुलस्य सम्बद्धता केन्द्रीयसंस्कृतविश्वविद्यालयपक्षतः अस्ति। अस्मिन् वर्षे मया केन्द्रीयसंस्कृतविश्वविद्यालयमाध्यमेन आयोजितायां संस्कृत ओलम्पियाड् प्रतियोगितायां प्रतिभागः कृतः। ऑनलाइन माध्यमेन सर्वं सम्यक् आसीत्। केवलम् अन्तर्जाले काचन समस्याः जाताः। अहं वाञ्छामि तासां सर्वासां समस्यानाम् अग्रिमवर्षे निवारणं भवेत्। यदा वयम् ऑनलाइन माध्यमेन परीक्षां दद्मः तदा अङ्कयोजने सारल्यं भवति। अन्यच्च कस्मिन् कस्यां वा कियती अर्हता अस्ति अस्यापि ज्ञानं भवति। अहं केन्द्रीयसंस्कृतविश्वविद्यालयमाध्यमेन आयोजितासु परीक्षासु प्रतिभागं गृहीतुकामास्मि। आशासे केन्द्रीयसंस्कृतविश्वविद्यालयः अग्रेपि एवमेव परीक्षाणाम् आयोजनं करिष्यति। धन्यवादः। मम नाम दृष्टिरस्ति। अहं विश्ववारा कन्यागुरुकुलस्य छात्रा अस्मि। अहं संस्कृत ओलम्पियाड् प्रतियोगितायां भागं गृहीतवती। अतीव सुन्दरः ज्ञानदृश्य मे अनुभवो विद्यते। परीक्षासम्बन्धी सर्वमपि विषयवस्तु अतीव सारल्येन अतीव सहजतया अन्तर्जालमाध्यमेन दीक्षापुस्तकानामाध्यमेन च प्राप्तम्। पाठ्यक्रमान्तर्गताः सर्वेपि श्लोकाः सर्वापि कथाश्च अतीव सहजतया अस्माकं ज्ञानं रुचिं च वर्धमाना आसीत्। अग्रेपि खलु संस्कृत ओलम्पियाड् परीक्षा फलिता स्यात् इति मे कामना प्रार्थना च जगदीश्वरः। धन्यवादः। नमामि। मीमांसा नामधेयास्मि। कन्यागुरुकुल चोटिपुरायां शास्त्री प्रथम सत्रार्थे अध्ययनरतास्मि। अस्मिन्नेव वर्षे सितम्बर् मासस्य 3 दिनाङ्के संस्कृत ओलम्पियाड् इत्येतस्मिन् प्रतिभागिता कृता। संस्कृत ओलम्पियाड् इत्यस्य पाठ्यक्रमः समीचीनमासीत्। मया समाहितचित्तेन पाठ्यक्रमं सज्जीकृतम्। प्रश्नपत्रमपि सुव्यवस्थितं विषयानुक्रमेण च आसीत्। अस्मिन् प्रतियोगितार्थं केन्द्रीयसंस्कृतविश्वविद्यालयाय धन्यवादं दातुं कामास्मि। मम एवमेव आशास्ति यत् भविष्ये इत्थमेव संस्कृत ओलम्पियाड् प्रतियोगितायाः आयोजनं भवेत्। अनेन सत्प्रयासेन विद्यार्थिनः बहु लाभान्विताः भवेयुः। धन्यवादः।